ఆది రచించిన ఈ అష్టకాలను పఠించడం వలన కలిగే లాభాలు ఏమిటో తెలుసుకుందాం భయం నుండి మరియు ప్రతికూలత శక్తుల నుండి రక్షణ కలుగుతుంది పాపాల నుండి విముక్తి కలుగుతుంది కర్మదోషాలు తొలగిపోతాయి జన్మజాతకంలోని దోషాలు తొలగిపోతాయి ఆధ్యాత్మిక పురోగతి కలుగుతుంది మార్గదర్శకంగా మనని ముందుకు నడిపిస్తుంది ధర్మ పదంలో నడిపిస్తాయి మార్గదర్శకత్వాన్ని చూపించే మార్గాలుగా మారుతాయి అడ్డంకులను తొలగిస్తాయి రుణ బాధలను తొలగిస్తాయి అనారోగ్య సమస్యలు తొలగిస్తాయి మానసిక స్వస్థత శాంతి కలుగుతుంది మరి ఇలాంటి శక్తివంతమైన అష్టకాలు విన్నా చదివినా ఎంతో పుణ్యఫలం లభిస్తుంది विश्वनादं जगन्नादनादं सदानन्दबाजं भवद्भव्यद्भवभूतेश्वरं भूतनादं शिवं शङ्करं शम्भुमीशानमीडे गलेरुण्डमालं तनो सर्पजालं महाकालकालं गणेशादिपालम् जटाजूटगङ्गोतरङ्गशालं शिवं शङ्करं शम्भुमीशानमीठे मुदा मण्डनं मण्डयन्तं महामण्डलं भस्मभूषादरं त्वम् अनादीं व्यापारमहामोहमारं शिवं शङ्करं शम् टोदो निवास महाहटाहटा महापापनाशन सदा सुप्रकाशम गिरीशम गणेशम सुशं महेशम शिव शंकर शंभुमशानी गिरीतात्मसृीताहम संस्थितं सर्वदा पन्नगेहं परब्रह्म ब्रह्मादिभिर्वान्द्रमान शिवं शङ्करं शम्भुमेशानमित्ये कपालं त्रिशूलं कराभ्यं ददानं पदाम्बुजो न मामयं कामद याणं सुराणं प्रदानं शिवं शङ्करं शम्भुमेशानमेते चरचन्द्रगात्रं गणानन्दपात्रं त्रिनेत्रं पवित्रं दनेशस्य मेत्रम् अपर्णाकलात्रं कलात्रं सदा सचि सचिरितं शिवं शे शम्भुमिशानमीड्ये हरं सर्पहारं चिता विभुविहारं भवं वेदसारं सदा निर्विकारम् स्मशाने वसन्तं मनोजं दहन्तम् शिवं शङ्करं शम्भुमिशानमीढ्ये स्वयं यः प्रपाते नराशूलपाने पटे श्रोत्ररत्नं त्रिः प्राप्य रत्नं सुपुत्रं सुदान्यं सुमित्रं कलत्रं विचैत्रस्म समाराध्यमोक्षं प्रायति ॐ नमः शिवाय नमः शिवार्पणं शिवाश्चकम् लिङ्गाष्टकं ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितक्षोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं देवमुनिप्रबलार्चितलिङ्गम् कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवदनकारणलिङ्गम् स्थितसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतवेष्टितक्षोभितलिङ्गं दक्ष तत्प्रणमामि सदा शिवलिङ्गम् कुङ्कुमचन्दनले पितलिङ्गम् पङ्कजहारशुशोभितलिङ्गम् सञ्चितपापविनाशनलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् देवगणार्चितसेवितलिङ्गम् बैर्भक्तभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गम् सर्वसमोद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् सुरगुरु सुरवरपूजितलिङ्गं सुरवर्णपुष्प सदा परात्परा परमात्मकलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् परात्पर परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् तत्प्रणमामि सदा शिवलिङ्गम् ॐ लिङ्गाष्टकमिदं पुण्यं या पटेचं शिवं सन्निधौ शिवलोकमवापुन पुनौति शिवेन सह मोदते बिल्वाष्टकम् त्रिदुलं त्रिगुणाकार तिनेतञ्च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम् त्रिशाखबिल्वपत्रै च अच्छद्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणं कोटिकन्यमहादानं तिलपर्वतकोटयः काञ्चनं शैलदानेन एकबिल्वं शिवार्पणम् काशीक्षेत्रिनिवासञ्च प्रयागे माधव दृष्ट्वाम् एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वरः नक्तं प्रविशामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठां च वैवाहिक तदा ताटकानि च सन्धानम् एकबिल्वम् शिवार्पणम् अखण्डबिल्वपत्रञ्चायुतं शिवपूजनं कृतं नाम सहस्रेण एकबिल्बं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गम् एकबिल्वं शिवार्पणम् सालग्रामेषु विप्राणम् ताटकम् दशकूपयोः यज्ञकोटिसहस्रस्य एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्रेषु आश्वमे दशता कृतौ च कोटिकन्यमहादानम् एकबिल्वं शिवार्पणम् बिल्वानां दर्शनं पुण्यम् स्पर्शनम् पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् सहस्रवेदपाठेषु ब्रह्मस्थापनामुच्यते अनेकव्रतकोटीनाम् एकबिल्वं शिवार्पणम् अन्नदानसहस्रेषु सहस्रोपनयनं तदा అనేక జన్మ పాపాని ఏక బిల్వం శివార్పణం బిల్వాష్టకం మిరం పుణ్యం యాపటే శివం సన్నిధో శివలోకమవాపునౌతి ఏక బిల్వం శివార్పణం ఓం నమ శివాయ నమః ఎంతో శక్తివంతమైన కాలభైరవాష్టకం రాహుదోషాలను విముక్తి కలిగిస్తుంది శత్రునాశనాన్ని కలిగిస్తుంది అలాంటి శక్తివంతమైన కాలభైరవాష్టకం దేవరాజ సేవ్యమాన పావనాగ్రిపంకజం వ్యాల యజ్ఞ సూత్రమిందు శేఖరం కృపాకరం నారదాది యోగి బృంద వందితం దిగంబరం కాశికాపురాదినాథ కాల భైరవం భజే భానుకోటి భాస్వరం భవాబ్ద తారకం పరం నీలకంఠమిర్ధదాయకం త్రిలోచనం కాళ కాళమంబుజాక్షమక్ష శూలమక్షరం కాశి భజే శూల టక పాశదంటీమాధి కారణం శ్యామ కాయమాదిదేవక్షరం నిరామయ विक्रमं प्रभुं विचित्र ताण्डवं प्रियं काशिका पुरादिनाद भजे मुक्तिमुक्तिदायकं प्रशस्त चारु विग्रहं भक्तवच्चलं स्थितम् समस्त लोक निग्रहम् निक, निकन्व मनो यज्ञ हेम किङ्क सत्कटिं काशिका पुरादिनाद भजे धर्मसेतुपालकं त्वदर्ममार्गनाशकम् कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्ण केशपाशोभिताङ्गमण्डलम् काशिका पुरादिनादकालभैरवं भजे रत्नपादुका निरन्तरम् ಮೃತ್ಯು ದರ್ಪಣ ಕರಾಳ್ರಂಶಭೀಷಣ ಕಾಶಿ ಕಾ ಕಾಳ ಭೈರವಂ ಭಜೆ ಅಟಾಹಾಸಿನ್ನತ ನಷ್ಟ ಮೃಗನಾಶನ ಅಷ್ಟಿಂ ಕಪಾಲ ಕಾಶಿ ಪುರಾಧಿ ಕಾಳ ಭೈರವಂ ಭಜೇ भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं का पुण्यपापशोधकं विभुं नीतिमार्ग गोविदं पुरातनं जगत्प्रभुं काशिका पुरादिनाथ भजे कालभैरवाष्टकं पटेतिटये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनम् शोकमोहदैन्यलोपकोपतापनाशनम् त्रेयया प्रयाति कालभैरवाग्रिं सन्निधं ध्रुवम् ॐ कालभैरवाय नमः ॐ नमः शिवाय नमः शिवार्पणं कालभैरवार्पणम् ॐवाय नमः शिवमङ्गलाष्टकम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषभरूढाय भीमाय व्याघ्रचरमाम्बराय च पशूनां पतयेतुभ्यं गौरीकान्ताय मङ्गलम् भस्मदूलितदेहाय व्यालयज्ञोपवीतेन रुद्राक्षमालभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सचिदानन्दरूपाय प्रमदेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टि स्थित्याकारिणे त्रयम्बकाय शान्ताय त्रिलोकेशाय मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुराग्नाय वासुदेवाय मङ्गलं सद्योजाताय शर्वाय भवज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चव्रक्ताय मङ्गलम् सदा शिवा स्वरूपाय नमः सत्पुरुषायां अघोरायाञ्च घोराय महादेवाय मङ्गलं श्रीचामुण्डप्रेरितेन रचितं मङ्गलास्पदं तस्यापीष्टप्रदं शम्भो या पटेऽनु मङ्गलाष्टकम् ॐ नमः शिवाय शिवार्पणम्